कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते एकादश स्कन्धे अथैकोनत्रिंशोऽध्यायः। उद्धव उवाच सुदुश्चरामि मां मन्ये योगचर्यामनात्मनः यथाञ्जसा पुमान् सिद्ध्येत् तन्मे ब्रूयञ्जसाच्युत। प्रायशः पुण्डरीकाक्ष युञ्जन्तो योगिनो मनः विषीदन्त्यसमाधानान् मनोनिग्रहकर्षिताः। अथात आनन्ददुगं पदाम्बुजं हंसाश्रयेरन्नरविन्दलोचन सुखं नु विश्वेश्वरयोगकर्मभिः त्वन्माययामि विहतानमानिनः। किं चित्रमच्युत्तवैतदशेषबन्धो दासेष्वनन्यशरणेषु यदात्मसात्त्वं यो रोचयत्सह मृगैः स्वयमीश्वराणां श्रीमत्किरीटतटपीडितपादपीठः तं त्वाखिलात्मदयितेश्वरमाश्रितानां सर्वार्थदं स्वकृतविद्विषजेत को नु। को वा भजेत् किमपि विस्मृतयेऽनुभूत्यै किं वा भवेन्न तव पादरजोजुषाम्नः। नैवोपयन्त्यपचितिं कवयस्तवेश ब्रह्मायुषापि कतमृद्धमुदस्मरन्तः। योऽन्तर्बहिस्तनुभृताम् अशुभं विधुन्वन् आचार्यचैत्यवपुषा स्वगतिं व्यनक्ति। श्रीशुक उवाच इत्युद्धव्येनात्यनुरक्तचेतसा पृष्टो जगत्क्रीडनकश्वशक्तिभिः गृहीतमूर्तित्रय ईश्वरेश्वरो जगादसप्रेम मनोहरस्मितः। श्रीभगवान् उवाच हन्त ते कथयिष्यामि मम धर्मान् सुमङ्गलान् या श्रद्धयाचरन् मृत्युं जयति दुर्जयं। कुर्यात् सर्वाणि कर्माणि मदर्थं शनकैः स्मरन् मय्यर्पितमनश्चित्तो मद्धर्मात्ममनोरतिः। देशान् पुण्यानाश्रयेत मद्भक्तैः साधुभिश्रितान् देवासुरमनुष्येषु मद्भक्ताचरितानि च। पृथक् सत्रेण वा मह्यं पर्वयात्रा महोत्सवान् कारयेद्गीतनृत्याद्यैर्महाराज विभूतिभिः। मामेव सर्वभूतेषु बहिरन्तरपावृतम् ईक्षेतात्मनि चात्मानं यथा खममलाशयः। इति सर्वाणि भूतानि मद्भावेन महाद्युते सौभाजयन्मन्यमानो ज्ञानं केवलमाश्रितः। ब्राह्मणे पुल्कषेस्तेने ब्रह्मण्यर्के स्फुलिङ्गिके अक्रूरे क्रूरके चैव श्रमदक्पण्डितो मतः। नरेष्वभीक्षणं मद्भावं पुंसो भावयतो चिरात् स्पर्धासु यातिरस्कारा साहंकारा वियन्ति। विसर्ज्य स्मयमानान् स्वान् दृशं व्रीडां च देहिकीं प्रणमे दण्डवद्भूमौ आश्वचाण्डालगोखरं। यावत् सर्वेषु भूतेषु मद्भावो नोपजायते तावदेवमुपासीत वाङ्मनकायवृत्तिभिः। सर्वं ब्रह्मात्मकं तस्य विद्ययात्ममनीषया परिपश्यन् नुपरमयेत् सर्वतो मुक्तसंशयः। अयं हि सर्वकल्पानां सदृचीनो मतो मम मद्भाव सर्वभूतेषु मनोवाक्कायवृत्तिभिः। न्ययङ्गोपक्रमे ध्वंसो मद्धर्मस्योद्धवान्वपि मया व्यवसितः सम्यक् निर्गुणत्वादनाशिषः। यो यो मयि परे धर्मः कल्प्यते निष्फलाय चेत् तदा यासो निरर्थः स्यात् भयादेरिव सत्तम। एषा बुद्धिमतां बुद्धिर्मनीषा च मनीषिणां यः सत्यमृतेनेह मृत्येनाप्नोति मामृतम्। एष ते विहितः कृत्स्नो ब्रह्मवादस्य संग्रहः समासव्यासविधिना देवानाम् अपि दुर्गमः।
अभीक्षणस्ते गदितं ज्ञानं विस्पष्टयुक्तिमत् एतद्विज्ञाय मुच्येत पुरुषो नष्टसंशयः सोऽविविक्तं तव प्रश्नं मयैतदपि धारयेत् सनातनं ब्रह्मगुह्यं परं ब्रह्मादिगच्छति य एतन्मम भक्तेषु सम्प्रदिद्यात्सु पुष्कलं तस्याहं ब्रह्मदायस्य ददाम्यात्मानमात्मना य एतत्समधीत पवित्रं परमं शुचि स पूयेता अहर्हर्मां ज्ञानदीपेन दर्शयन् य एतच्छ्रद्धया नित्यम् अव्यग्र शृणुयान्नरः मयि भक्तिं परां कुर्वन् कर्मभिर्न स वर्जते अप्युद्धव त्वया ब्रह्म सखे समवधारितम् अपि ते विगतो मोह शोकश्चाशौ मनोभवः नैतत्त्वत्वाय दाम्भिकाय नास्तिकाय शठाय च अश्रुशोरोर्भक्ताय दुर्विनीताय दीयताम् एतैर्दोषैर्विहीनाय ब्रह्मणाय प्रियाय च साधवे शुचये ब्रूयात् भक्तेश्चाश्रुदयोषिताम् नैतद्विज्ञाय जिज्ञासोर्ज्ञातव्यम् अवशिष्यते पीत्वा पीयूषममृतं पातव्यं नावशिष्यते ज्ञाने कर्मणि योगे च वार्तायां दण्डधारणे यावानर्थो नृणां तात तावास्तेऽहं चतुर्विधः नृत्यो यदा त्यक्तसमस्तकर्मा निवेदितात्मा विचिकीर्षितो मे तदामृतत्वं प्रतिपद्यमानो मयात्मभूयाय च कल्पते वै। श्रीशुक उवाच स एवमादर्शितयोगमार्गस्तदोत्तमश्लोकवचो निशम्य बद्धाञ्जलिप्रीत्युपरुद्धकण्ठो न किञ्चिदूचेषु विष्टव्यचित्तं प्रणयावघूर्णं धैर्येण राजन् बहुमन्यमानः कृताञ्जलिप्राह यदुप्रवीरं शीर्ष्णास्प्रशंस्तचरणारविन्दम्। उद्धव उवाच विद्रावितो मोहमदान्धकारो याश्रितो मे तव सन्निधानात् विभावसो किं नु समीपगस्य शीतं तवोभिप्रभयन्त्यजाद्य प्रत्यर्पितो मे भवतानुकम्पिना भृत्याय विज्ञानमय प्रदीपः हित्वा कृतज्ञस्तव पादमूलं कोऽन्यत् समीयाशरणं त्वदीयं विघ्नस्य मे सुदृढः स्नेहपाशो दाशार्हविष्ण्यन्धकसात्वतेषु प्रसारितषष्टिविवृद्धये त्वया स्वमायया यात्मशुबोधहेतिना नमोऽस्तु ते महायोगिन् प्रपन्नम् अनुशाधि मां यथा त्वच्चरणाम्भोजे रतीशादनपायिनी। श्रीभगवान् उवाच गच्छोद्धव मया दिष्टो वदर्याख्यं ममाश्रमं तत्र मत्पादतीर्थोदे स्नानोपस्पर्शनैः शुचिः ईक्षयालकनन्दाया विधूताशेषकल्मष वशानो वल्कलान्यङ्ग वन्यभुक्षुकनिःस्पृह तितिक्षुर्द्वन्द्वमात्राणां सुशीलसंयतेन्द्रियः शान्तसमाहितधिया ज्ञानविज्ञानसंयुतः मत्तोऽनुशिक्षितं यत्ते विविक्तमनुभावयन् मय्यावेशितवाक्चित्तो मद्धर्मनिरतो भव अतिव्रज्य गतिस्तिस्रो मामेष्यसि ततः परम्। श्रीशुक उवाच स एव मुक्तो हरिमेधशोद्धवः प्रदक्षिणं तं परिषत्य पादयोः शिरो निधायाश्रुकलाविरार्दधीः न्यषिञ्चदद्वन्द्वपरोऽप्यपक्रमे सोऽदुस्त्यजस्नेहवियोगकातरो न शक्नुमस्तं परिहातुमातुरः कृच्छं ययौ मूर्धनिभृत्य पादुके बिभन्नमस्कृत्य ययौ पुनः पुनः ततस्तमन्तर्हृदि सन्निवेश्य गतो महाभागवतो विशालां यथोपदिष्टां जगदेकबन्धुना तपसमास्थाय हरेरगाद्गतिं य एतदानन्तसमुद्रसम्भृतं ज्ञानामृतं भागवताय भाषितं
कृष्णेन योगेश्वरसेविताङ्घ्रिणा सत्श्रद्धया सेव्यजगद्विमुच्यते भवभयमपहन्तुं ज्ञानविज्ञानसारं निगमकृदुपजन्ये भृङ्गवद्वेदसारम् अमृतमुदरितश्चापाययद्भृत्यवर्गान् पुरुषमृषभमाद्यं कृष्णसंज्ञं नतोऽस्मि। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे 29 श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।